ईपीजी पाठशालायां तत्त्वभवतां समेषां स्वागतम्। अहं प्रभाकर प्रसादः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सर्वदर्शन विभागे सहायकाध्यापकः। पत्रस्य संख्या 12। पत्रस्य विषयः मानवीयोदय ग्रन्थः। अद्य पाठः प्रवर्तते कर्मसामान्योः विवेचनम् इति। तत्र मानवीयोदय ग्रन्थे भागद्वयेन विभक्ते द्वितीये प्रमेयभागे द्रव्यगुणकर्मसामान्य अभावेति पञ्चपदार्थाः विवेचिताः। तत्र क्रमः आदौ द्रव्यपदार्थः विवेचितः, तदनन्तरं सामान्यपदार्थः विवेचितः, तदनन्तरं गुणपदार्थः विवेचितः, तदनन्तरं कर्मपदार्थः विवेचितः, अन्ते च अभावपदार्थः विवेचितः। अत्र सामान्यपदार्थः मीमांसकानाम् अत्यन्तम् आवश्यकः। यतः शब्दस्य तदर्थस्य शब्दार्थयो सम्बन्धस्य च नित्यत्वात् वेदः नित्यः अपौरुषेयश्चेति मीमांसकानां सिद्धान्तः। तदाश्रित्यैव वेदप्रतिपाद्यः अर्थो धर्मः तद्विचारार्थं प्रवृत्तमिदं शास्त्रं मीमांसाशास्त्रम्। अत्र शब्दस्य अर्थः कः इति विवेचनावसरे अथ गौर् इत्यस्य शब्दस्य अर्थः कः इति भाष्ये शब्दस्य अर्थः आकृतिरेव इत्युक्तं। तत् आकृतिपदेन सामान्यं गृह्यते। आक्रियते निरूप्यते व्यक्तिः ययेति आकृतिः सामान्यम् इत्यर्थः। अतः भाष्यकार्ये उक्तं द्रव्यगुणकर्मणां सामान्यम् आकृतिः। एवञ्च आकृतिः जातिरेव न तु संस्थानविशेषः। आकृतेः संस्थानविशेषत्वे शक्तिग्रहो न स्यात्। यतः व्यक्तेः शब्दार्थत्वे शक्तिग्रहो न भवति। यतः व्यक्तीनाम् अनन्त्यात् गो व्यक्तिरेव गोशब्दस्य अर्थश्चेत् शक्तिग्रहः दुर्लभः भवति। एवञ्च व्यभिचारोऽपि भवति। एकस्मिन् गो व्यक्तिविशेषे अयं गौः इति कथिते व्यक्त्यन्तरेपि गौशब्दः तत्र प्रयुज्यते। तत्र गोशब्दार्थो नास्ति, गोशब्दः प्रयुज्यते इति व्यभिचारः। एवञ्च आनन्त्यव्यभिचाराभ्यां शब्दस्य आकृतिरेव अर्थः। अतः आकृतेः शब्दार्थत्वं मीमांसकैः स्वीक्रियते। एतदर्थम् आकृतिस्तु परार्थत्वात् इति प्रथमाध्याये तृतीयपादे अन्तिमे अधिकरणे प्रतिपाद्यते। तत्र लोकवेदाधिकरणम् अस्ति। लोकवेदाधिकरणे लोके वेदे च शब्दस्य तदर्थस्य च ऐक्यं प्रतिपाद्यते। तदनन्तरं द्वितीयवर्णके शब्दस्य अर्थः आकृतिरेव। आकृतिश्च जातिरेव न तु संस्थानविशेषः। अतः मानवीयोदयग्रन्थे आकृतेः प्रतिपादनं क्रियते। प्रतिपादनं नाम अत्र स्वपक्षसाधनपरपक्षनिराकरणाभ्यां भवति। आदौ आकृतेः किं लक्षणम्, आकृतिः अर्थात् जातिः कुत्र तिष्ठति इति विचार्यते। तदनन्तरं बौद्धानाम् अपोहवादः। बौद्धाः आकृतिं नाङ्गीकुर्वन्ति, तत्स्थाने अपोहवादं प्रतिपादयन्ति। तदर्थम् अपोहः कः, अपोहेन आकृतेः चरितार्थता भवति वा न वा इत्यादिकं सर्वं विविच्यते। अतः अत्रापि अद्य पाठे प्रथमं सामान्यपदार्थस्य विवेचनं क्रियते। तदनन्तरं कर्मपदार्थस्यापि विवेचनं भविष्यति। कर्मणां विवेचनं मीमांसाशास्त्रस्य प्रधानं विषयभूतमस्ति। यतः धर्मः कर्मात्मकः इति मीमांसकैः स्वीक्रियते। अतः कर्मपदार्थस्यापि विवेचनं क्रियते। धर्मस्यापि कर्मत्वमेव न तु कर्मजन्य अपूर्वत्वम् इत्यपि प्रतिपाद्यते।
अतः इदानीम् आकृतेः किं लक्षणम् इति किञ्चित् विवच्यते। व्यक्तिगतत्वे सति नित्यत्वे सति प्रत्यक्षज्ञानगोचरत्वं जातित्वं। व्यक्तिगता जातिः इत्येव लक्षणोक्तौ घटादिव्यक्तिगते रूपादावतिव्याप्तिः अतः नित्यत्वे सति उपादत्तं। व्यक्तिगता नित्या जातिः इति जाते लक्षणं क्रियते चेत् आकाशकालादीनां गुणे परिमाणादावतिव्याप्तिः अतः प्रत्यक्षज्ञानगोचरत्वमित्युक्तम्। अत्र शङ्का उदेते, ननु भाट्टेः आकाशादि विबुद्धव्यानां प्रत्यक्षत्वम् इष्यते, अतः तेषां परिमाणादिगुणानामपि प्रत्यक्षत्वात् प्रत्यक्षगोचरत्वस्य निमेषेण कृते लक्षणेपि आकाशादिपरिमाणमादाय अतिव्याप्ति तदवस्थैवेति चेत् उच्यते। आकाशकादिगात्माख्यानां चतुर्णां द्रव्याणां प्रत्यक्षत्वेपि तेषां गुणाधीनां प्रत्यक्षत्वं नाभ्युपगम्यते, अनुमानेनैव सिद्ध्यति इति स्वीक्रियते। विवादपदानि द्रव्याणि विबुद्धव्याणि निर्वयोद्रव्यत्वात् इत्यनुमानम् अत्र वक्तुं शक्यते। आत्मनः विभुत्वस्य सर्वैरपि स्वीकारातो आत्मार्थदृष्टान्तो भवितुम् अर्हति। न च परमाणुषु विचारः तार्किकसम्मतानां परमाणूनां निर्वयवानां भाट्टेन स्वीकारां न दोषः। नैयायिकानां परमाणुस्वीकारस्य न कदाप्यनीदृशं जगत् इति न्यायेन निराक्रियते। अतः निरवयपरमाणुसद्भावे प्रमाणाभावात् मनसश्च विभुत्वात् न कुत्रापि अस्य अनुमानस्य व्यभिचारः अस्ति इति अनुमानेनैव आकाशादीनां परिमाणं निश्चीयते। आकाशः विभुः इति तत्र प्रत्यक्षाभावात् लक्षणस्य अतः नातिव्याप्तिः। नित्यत्वे सति प्रत्यक्षज्ञानगोचरत्वं जातित्वम् इत्युक्तौ आकाशादावतिव्याप्तिः स्यात्, अतः व्यक्तिगता नित्या प्रत्यक्षगम्या इति जातिलक्षणम् उक्तम्। इदं विबुद्धव्यसंयोगे अर्थात् विबुद्वयसंयोगः अङ्गीक्रियते, तत्र अतिव्याप्तं। संयोगस्य सर्वदा दुष्टत्वात् जातेस्तु व्याप्यवृत्त्या एकवस्तुनिष्ठत्वात् संयोगस्य अव्याप्यवृत्त्या वस्तुद्वयनिष्ठत्वात् जातिस्तु यथा घटे रूपं कृष्णं नीलमिति व्याप्यवृत्त्या तिष्ठति तथा व्याप्यवृत्त्या व्यक्तिसर्वगतेति नात्र अतिव्याप्तिः। उक्तञ्च जातिर्व्यक्तिगता नित्या प्रत्यक्षज्ञानगोचरा भिन्ना भिन्ना च सा व्यक्तेः कुमारिलमते मतः। जातिस्वरूपे बौद्धानाम् आक्षेपाः। बौद्धाः जातिपदार्थमेव न स्वीकुर्वन्ति, तत्स्थाने अपोहवादम् अविषिञ्चन्ति। घटशब्दश्रवणसमनन्तरं घटे एव प्रवृत्ते दर्शनात् घटेतरव्यावृत्तिरेव घटशब्देन बोध्यते इति घटेतरव्यावृत्तिरेव घटशब्दस्य अर्थः इति अपोहवादेन घटत्वादिजातिकृत्यं समर्थयन्ति। अतः प्रत्यक्षस्थलेपि घटप्रत्यक्षेण घटेतरव्यावृत्तिरेव गृह्यते इति येनेन्द्रियेण या व्यक्तिर्गृह्यते तेनेन्द्रियेण तन्निष्ठा जातिः गृह्यते इति जातेः प्रत्यक्षत्वम् अस्तीति या कल्पना वैदिकानां सा व्यर्था। अतः जातिः नास्त्येवेति बौद्धानां मतं। किञ्च युक्तिभिः जातिपदार्थस्य उपपादनमपि न शक्यते इति बहुधा तर्कं बौद्धाः प्रतिपादयन्ति। तदित्थं जातिः सर्वगता व्यक्तिगता वा इति चिन्तनीयं। यतः केचन नैयायिकाः जातेः सर्वगतत्वं स्वीकुर्वन्ति, अत्र मीमांसकाः भाट्टाः अर्थात् मानवीयोदयकाराः जातेः व्यक्तिगतत्वं स्वीकुर्वन्ति। तत्र पक्षद्वयमपि न सङ्गच्छते इति बौद्धानाम् आक्षेपः। यदि सर्वगता जातिस्तदा घटत्वजातिः सर्वत्र पटादावपि उपलभ्येत। यदि व्यक्तिगता जातिश्चेत् व्यक्तीनाम् अनित्यत्वात् जातिः व्यक्त्युत्पत्तिपूर्वं व्यक्तिनाशानन्तरं च कुत्र तिष्ठति इति वक्तव्यं। व्यक्त्यन्तरे इति वक्तुं न शक्यते। निष्क्रियत्वात् जातेः व्यक्त्यन्तराद् व्यक्त्यन्तरे गमनागमनयोः असम्भवात्। जाते अनित्यत्वे एकव्यक्तिनाशात् जातिर्नष्टेति व्यक्त्यन्तरे घटादिबुद्धिर्न स्यात्। किञ्च जातिः व्यक्तिं व्याप्य तिष्ठति एकदेशे वा इत्यपि विचारणीयम्। तत्र यदि व्यक्तिं व्याप्य तिष्ठति चेत् सर्वेषां घटभागानाम् अदर्शने घट इति ज्ञानं न स्यात्, यतः आकृतिरेव शब्दार्थः इति स्वीकृतः। यदि च एकदेशे तिष्ठते तदा व्यक्तेः पादेनापि स्तनकार्यप्रसङ्गः इति यथा अवयवी अवयवेषु व्याप्य तिष्ठति उत एकदेशे इति विकल्पे आपत्तिरुच्यते, तथा जातिपक्षेपि आपत्तिः बौद्धैरुच्यते। किञ्च जातेः नित्यत्वपक्षे व्यक्तिनाशे जातिः कुत्र गच्छति इति वक्तव्यं। न नश्यति नित्यत्वात्, नापि व्यक्त्यन्तरे गच्छति व्यक्त्यन्तरे जातिद्वयप्रसङ्गात् तदुक्तं बौद्धैः। नायात् तत्र आसीद् अस्ति पश्चान्न चां शवान् जहाति पूर्वं नाधारमहो व्यसनि सन्ततिः इति बौद्धानाम् आक्षेपस्य समाधानम्। अत्रोच्यते जातिः सर्वगता व्यक्तिगता इति पक्षद्वयमपि उपपादयितुं शक्यते। जातिः सर्वगता इति पक्षे व्यक्तेः व्यञ्जकत्वस्वीकारात् सर्वत्रोपलब्धिप्रसङ्गे इति आपत्तिं न युक्ता।
जातिः व्यक्तिगता इति पक्षे जातिव्यक्त्योः तादात्म्यं स्वीक्रियते। अतः व्यक्तेरुत्पत्तिकारणादेव जातेस्तन्वयः व्यक्तेर्विनाशकारणादेव जातेस्ततः वियोगः इति उपपद्यते। यद्यपि जातिः निष्क्रिया तथापि जातिव्यक्त्योः तादात्म्यसम्बन्धस्वीकारात् व्यक्त्युत्पत्तौ जातेरन्वयः व्यक्तिनाशे जातेस्ततः वियोग इत्युच्यते। यतः तादात्म्यञ्च भेदसहिष्णुभेदः अपृथक्सिद्धपदार्थेष्वेव तादात्म्यम् उपपद्यते। पृथक्सिद्धपदार्थेषु हि अयं नियमः अन्यत्रावस्थितस्य अन्येन अन्वयः गतिपूर्वकः इति भवति। जातिव्यक्त्योस्तु अपृथक्सिद्धत्वात् निष्क्रियत्वादपि जातेः व्यक्तियोगवियोगौ उपपद्येते। न हि दृष्टे अनुपपन्नं नाम इति भाष्योक्तदिशा दृष्टत्वादेव जातेः व्यक्तिगतत्वे न काप्यनुपपत्तिः। पृथक्सिद्धवस्तुषु घटपटादिषु सक्रियस्यैव गमनागमनयोः सत्वात् अन्यत्रापि अपृथक्सिद्धेष्वपि नियमः आरोप्यते चेत् तन्न युक्तं। येन केनचित् साधर्मेण अन्यधर्मस्य अन्यत्रारोपे सति विश्वस्य संकरप्रसंगात्। यद्यपि व्यक्तिसामान्योः तादात्म्यसम्बन्धस्य भाट्टैः स्वीकाराद् व्यक्तिगता जातिः सर्वगता जातिः इति पक्षद्वयमपि उपपद्यते, तथापि अत्र मानवयोदयग्रन्थकारैः व्यक्तिगता जाति इति पक्षमवलम्ब्यैव लक्षणं जातेरुक्तं। व्यक्तिगता इति घटत्वजातिः सकलघटव्यक्तिषु स्थिता इत्यर्थः। सर्वगता इति घटत्वजातिः घटपटकटादिषु सर्वत्र स्थिते इत्यर्थः। न च गोत्वादिजातो प्रमाणाभावात् प्रमाणसिद्धेष्वेव तत्त्वेषु हि अयं न्यायः न दृष्टे अनुपपन्नं नाम। अतः जातिकल्पनायां दोषस्य युक्तत्वात् जातिकल्पनेव न युक्तः। उक्तञ्च प्रमाणवञ्च दृष्टानि कल्प्यानि सुबहून्यपि बालाग्रशतभागोऽपि न कल्प्यो निष्प्रमाणकः इति वाच्यं। गोत्वादिजातो प्रत्यक्षमेव प्रमाणं। शाबलेयादिषु गोविशेषेषु अनुवर्तमानः महिषादिभ्यो व्यावृत्तः गौरित्येकाकाराभासः प्रत्यक्षगम्यत्वं गोत्वादिजातेः प्रतिपादयति। अतः जातेरपि प्रमाणसिद्धत्वात् न हि दृष्टे अनुपपन्नम् इति न्यायेन जातिविषयकाक्षेपाणां समाधानं युक्तम्। अपोहवादनिराकरणं। रक्तघटपीतघटनीलघटादिभिन्नेषु सर्वेषु घटेषु घट इत्येकाकाराभासः घटेतरनिवृत्तिमात्रविषयः इति बौद्धानां वादः अपोहवादः इत्युच्यते। अत्र घट इति जायमानस्य प्रत्ययस्य निषेधपरत्ववर्णनं बौद्धानां न युक्तं। यतः घटोऽस्ति घटो नास्ति इति प्रत्ययद्वये एको विधिमुखेन जायमानः अपरश्च निषेधमुखेन जायमानः इति स्पष्टं ज्ञानद्वयं विधिमुखेन जायमानस्यापि निषेधमुखेन वर्णनम् अतः न युक्तं। किञ्च घटेतरनिवृत्तिरपि घटज्ञानादीनेति तदर्थमपि घटत्वस्य भानं पूर्वं स्वीकार्यं। घटेतरनिवृत्ति इत्यत्रापि निषेधद्वयस्य सत्वात् घटत्वजातिरेव अपोह इति शब्दान्तरेण कथ्यते इत्युक्तं भवति। उक्तञ्च भट्टाचार्यैः अगो निवृत्तिसामान्यं वाच्यं यैः परिकल्पितं गोत्वस्त्वेव तैरुक्तमागोपोहगिरा स्फुटम्। अत्र अगोपोहगिरा अगो व्यावृत्त्यर्थात् अगो व्यावृत्त्यर्थं गोत्वं स्वीकृतमेव इत्यर्थः। न च वृक्षेषु वनबुद्धिवद् व्यक्तिषु जातिः कल्पितेति वाच्यं। वृक्षातिरिक्तस्य वनस्यैव अभावात् तत्र वनबुद्धिः कल्पितेति युक्तम्। अत्र तु भिन्नेष्वपि घटेषु घट इत्येकाकारप्रतीतेः बाधभावात् प्रत्यक्षेण अनेन घटत्वजाति अस्ति इत्येव युक्तं। तदेवं गोत्वादिजातिः प्रत्यक्षेणैव सिद्धेति गौरित्येकाकारप्रतीतेः अपोहनिबन्धनेन उपपादयितुम् अशक्यत्वात् गोत्वजातिः स्वीकार्या एव। एवं गोत्वजातिवत् जातिसामान्यस्यैव स्वीकार्यत्वं सिद्ध्यति। जातिविषये प्राभाकराणां मतं। प्राभाकराः जातिं स्वीकुर्वन्ति, तन्मते जातेः लक्षणं किञ्चित् भिन्नं स्वीकृतम्। आश्रयतो भिन्ना प्रत्यक्षज्ञानगोचरा पूर्वाकारावमर्शेन विज्ञेया जातिरिति। जातिरियम् अनित्यद्रव्येष्वेव स्वीक्रियते। जातिद्रव्योः सम्बन्धः समवायः न तु तादात्म्यम्। एवञ्च नित्यम् एकं प्रातिस्विकरूपेण अनित्यद्रव्येकसमवेतं सामान्यं। सत्वं नाम महासामान्यम् अर्थात् पराजातिः प्राभाकरैः न स्वीक्रियते। एवं शब्दत्वब्राह्मणत्वादीनापि जातित्वं न स्वीक्रियते। पूर्वाकारामर्शाभावात् सत्वशब्दत्वब्राह्मणत्वादिजातयः न स्वीक्रियन्ते। प्राभाकरमतस्य समीक्षणं। प्राभाकराणां लक्षणे आशयतो भिन्ना प्रत्यक्षज्ञानगोचरा जातिः इति तु युक्तं, परन्तु
पूर्वाकारामर्शेन विज्ञेय इत्यस्य को भावः इति तु चिन्तनीयं। यदि पूर्वाकारामर्शो नाम पूर्वानुभूतानां सर्वेषाम् अमर्शः विवक्षितः तदा शावलेयाख्यगोविशेषं दृष्ट्वा बाहुलेयाख्यगोविशेषस्य पश्यतः पुरुषस्य शावलेयीगतानां सर्वेषाम् आकाराणां बाहुलेयाम् अभावात् बाहुलेयां गौरित्यवभासो न स्यात्। यदि च पूर्वाकारामर्शो नाम कतिपयानाम् अवयवानाम् अवमर्शः इत्युच्यते तदा पृथिवीजलादिषु द्रव्येषु गोत्वादिषु जातिषु च रूपरसादिषु गुणेषु गमनादिकर्मसु च एकस्य अन्यत्र सर्वाकाराणाम् अवमर्शाभावेपि सत्सदिति प्रतीत्या सत्वं नाम महासामान्यमस्ति इति आशयनीयम्। एवम् अश्रुतशब्दस्य श्रवणेपि अयं शब्दः इत्यवभासस्य प्रत्यक्षत्वात् शब्दत्वजातिरपि स्वीकार्या। एवम् अयं ब्राह्मणः इति चक्षुषा ब्राह्मणत्वजातिरपि गृह्यते इति स्वीकार्यम्। अविप्लुतब्राह्मणमातापितसम्बन्धोत्पन्नत्वज्ञानानुगृहीतं चक्षुरेव ब्राह्मणत्वग्राहकमिति ब्राह्मणत्वसामान्यं प्रत्यक्षमेव। तदेवं सत्वं शब्दत्वं ब्राह्मणत्वादिकमपि सामान्यमिति युक्तम्। जातिविषये न्यायदर्शनस्य मतं। न्यायदर्शने जातेरिदं लक्षणम् उच्यते। नित्यत्वे स्थित अनेकसमवेतत्वं जातिरिति। जातिः नित्या अनेकेषु पदार्थेषु समवायसम्बन्धेन वर्तमाने इत्यर्थः। जातौ जातिः न स्वीक्रियते अनवस्थापत्तिः। आकाशादपि न जातिः यतः एकव्यक्तिकत्वात्। एवं जातिबाधकानि षट् सन्ति इति नैयायिकाः वदन्ति। व्यक्तेरभेदस्तुल्यत्वं संकरोत्थानमस्थितिः रूपहानिरसम्बन्धो जातिबाधकसंग्रहः। आकाशत्वस्य जातो व्यक्तेरभेदः बाधकः। घटत्वकलशत्वादीनां जातीनां भेदे तुल्यत्वं बाधकम्। भूतत्वमूर्तत्वयोः जातिभेदे संकरः बाधकः। जातेः जातिमत्वे अनवस्थाबाधिका। विशेषपदार्थस्य जातिमत्वे रूपहानिर्बाधिका। समवायाभावयोः जातिमत्वे असम्बन्धः बाधकः इति नैयायिकानां मतम्। अत्र न्यायदर्शनस्य समीक्षा। समवायसम्बन्धश्च भाट्यैः न स्वीक्रियते इति नित्यत्वे सत् अनेकसमवेतत्वम् इति लक्षणं न युक्तं। जातौ जातिः न स्वीक्रियते इत्यपि समीचीनं नास्ति। सत् सामान्यम् इत्यवभासा तु सामान्येपि सत्वं नाम जाति अस्ति इति स्वीकार्यं। गोत्वे गोत्वस्य स्वीकारे द्रव्यत्वे द्रव्यत्वान्तस्य स्वीकारे वा स्यादनवस्था। गोत्वे द्रव्यत्वे इत्येवं सामान्येषु सत्वजाते अंगीकारे नास्त्यनवस्थादोषः। घटस्सन् सामान्यं सत् इति प्रतीत्योः अविशेषात् एकत्र सत्वं स्वीक्रियते अन्यत्र सत्वं न स्वीक्रियते इति कथनं न संगतम्। तदेवं द्रव्यगुणकर्मसामान्येषु जातिरस्ति इति युक्तम्। एवं जातिपदार्थः इदानीं विवेचितः। इदानीं कर्मपदार्थविवेचनं भवति। कर्मपदार्थविवेचनं कर्मलक्षणं। संयोगविभागयोः अनपेक्षं कारणम् अविभुद्द्रव्यमात्रस्थं कर्म। कर्म च प्रत्यक्षम्। उत्क्षेपणावक्षेपणाकुञ्चनप्रसारणगमनभेदात् कर्म पञ्चविधम्। अत्र संयोगविभागयोः अनपेक्षं कारणम् इत्येव लक्षणं क्रियते चेत् समीचीनम्। अविभुद्द्रव्यमात्रस्थमिति तु स्वरूपकथनं। संयोगविभागयोः कारणम् इत्येतावन्मात्रोक्तौ संयोगविभागयोरेव अतिव्याप्तिः। संयोगस्य विभागस्य च क्रमेण संयोगस्य विभागस्य च कारणत्वात् अतः अनपेक्षं कारणम् इत्युक्तम्। तयोः अनपेक्षकारणत्वाभावान् अतिव्याप्तिः अतः लक्षणमिदं निर्दुष्टम्। कर्म प्रत्यक्षमेव यथा अनन्यता सिद्धेन्द्रिय अन्वय व्यतिरेकानुविधानात् घटादीनां प्रत्यक्षत्वम् इष्यते तथा कर्मणोपि इन्द्रियसन्निकर्षे सति ज्ञानम् इन्द्रियसन्निकर्षाभावे ज्ञानाभावः इति इन्द्रियान्वय व्यतिरेकानुविधानात् प्रत्यक्षत्वमेव युक्तं। कर्म प्रत्यक्षमिति न स्वीक्रियते चेत् कर्मणि प्रमाणान्तराप्रसरातो कर्मणः सिद्धिरेव न स्यात्। कर्म एव क्रिया इत्यपि उच्यते। विभुद्द्रव्येषु विभुद्द्रव्याणां सर्वगतत्वादेव कर्म नास्ति। अतः अविभुद्द्रव्येषु कर्म नास्ति इति भवति। कर्मद्रव्योर्मध्येपि तादात्म्यसम्बन्धः। कर्मद्रव्योः तादात्म्यस्य स्वीकारादेव द्रव्याभावे द्रव्यस्य प्रतिनिधिः विधीयते। प्रतिनिधिभूतद्रव्येण क्रियमाणमपि कर्म पूर्वकर्मणः न विद्यते। अतएव व्रीहिभिः अनुष्ठितः दर्शपूर्णमासयागः व्रीह्यभावे यवैरनुष्ठितः स एव यागो भवति नान्यः। एतच्च मीमांसादर्शने षष्ठे अध्याये तृतीयपादे तृतीय अधिकरणे प्रतिपादितं। क्रियाणाम् आश्रितत्वात् द्रव्यान्तरे विभागः स्यात् इति पूर्वपक्षेण क्रियाद्रव्याश्रितातः क्रियाद्रव्योरभेदात् द्रव्यभेदे क्रियाभेदः स्यादित्याक्षेपे प्राप्ते
अपि वा व्यतिरेकाद् रूपशब्दाविभागाच्च गोत्वद् ऐककर्म्यं स्यान् नामधेयञ्च सत्त्वतो इति क्रियाद्रव्योरभेदोऽस्ति भेदोऽप्यस्ति इति तादात्म्यं स्वीक्रियते। अतः द्रव्यभेदे न क्रियाभेदे इति प्रतिनिधि सिद्ध्यति इति समाहितम्। उक्तञ्च द्रव्यस्यैव क्रियानाम रूपं नार्थान्तरं ततः तदात्मनश्च तद्भेदे न भवेद् भिन्नता कथं तदात्मनोऽपि त्वस्यैव व्यतिरेकः कियानपि जातिवद्गुणवच्चातस्तद्भेदेऽपि न भिद्यते। अतः द्रव्यभेदान्न कर्मभेदः। अतएव द्वितीये कर्मभेदे षट् सन्ति निमित्तानि इति स्वीकृतानि। तानि च शब्दान्तरम् अभ्यासः संज्ञा संज्ञा गुणः प्रकरणान्तरम् इति षट्। तदेवं कर्म प्रत्यक्षं द्रव्यकर्मणोः तादात्म्यसम्बन्धः इति भाट्टमतेन निरूपितं। कर्मविषये प्राभाकरमतं। प्राभाकरापि विभागसंयोगयोः अनपेक्षं कारणं कर्म इति स्वीकुर्वन्ते। परन्तु प्राभाकरमते कर्म न प्रत्यक्षं संयोगविभागानुमेयमेव। संयोगविभागानपेक्षहेतुत्वविधया एकमेव परिस्पन्दात्मकं कर्म तद्विशेषा एव उत्क्षेपणादयः। अनुमानञ्च इत्थं विमतं कर्म परोक्षं कर्मत्वात् आदित्यगतकर्मवत्। इन्द्रियान्वय व्यतिरेकानुविधानञ्च संयोगविभागरूपलिङ्गदर्शनेन अन्यथा सिद्धम्। उक्तञ्च परोक्षं कर्म कर्मत्वात् आदित्यगतकर्मवतो अक्षतद्भावभावित्वं क्षीणं लिङ्गस्य दर्शने। अत्र प्राभाकरमते कर्मणः अनुमेयत्वं यदुक्तं ग्रन्थेऽत्र महता प्रयत्नेन खण्डितं। प्राभाकराः धर्माधर्मयोः आत्मगुणत्वमेव प्रतिपादयन्ति। स च धर्मः अपूर्वमेवेति वदन्ति। तथा हि विधायकवेदलक्षणः आत्मगुणो धर्मः कर्तुः सुखाभ्युदय मोक्षहेतुः श्रेयस्करे हि धर्मशब्दः प्रसिद्धः। अपूर्वमेव श्रेयस्करम् अतः अपूर्वमेव धर्मः। तत्साधने लाक्षणिकः अतः शास्त्रभेदाद् भेदः। विशुद्धाभिसन्धिसापेक्षात् आत्मनस्संयोगाद् उत्पन्नः अन्त्यफलज्ञानाद् विनश्यति। अधर्मश्च प्रतिषेधलक्षणः प्रत्यवायहेतुः पुरुषगुणः। प्रतिषिद्धकर्मानुष्ठान विहिताकरणप्रमाददुष्टाभिसन्धि सापेक्षाद् आत्मनस्संयोगाद् उत्पद्यते। प्रत्यवायफलप्राप्त्या विनश्यति। ग्रन्थेऽत्र धर्माधर्मयोः यागहिंसादिकर्मत्वम् इष्यते। अतः प्राभाकरमतमिदं खण्डितं। प्राभाकरमतस्य समीक्षणं कर्मानुमेयमिति संयोगविभागयोरेव प्रत्यक्षत्वमिति कथनं न सङ्गच्छते। पाषाणहस्तयोः संयोगविभागाभ्यां पाषाणेऽपि कर्मकल्पना प्रसज्यते। न च अर्थान्तरविभागपूर्वक अर्थान्तरसंयोगस्यैव कर्मानुमापकत्वम् इति पाषाणे तु हस्तस्यैव संयोगविभागदर्शनात् पाषाणे कर्मकल्पनापत्तिर्नास्तीति वाच्यं। शेन वियुक्ते हस्तसंयुक्ते च पाषाणे कर्मकल्पनापत्तेः तादवस्थ्यात्। किञ्च अंधकारे खद्योतः पतितः इत्यनुभवस्य प्राभाकरमते निरालम्बनं स्यात्। यतः तन्मते अंधकारस्यैव अभावात् तेन सह संयोगविभागदर्शनानुभवत्तेः कर्मानुमानं वक्तुं न शक्यते। कर्म प्रत्यक्षवादिनां तु खद्योतप्रकाशेन पतनक्रिया प्रत्यक्षगम्येति न दोषः। न च कर्मणां प्रत्यक्षत्वे नौखादिरूढस्य सक्रियायामपि नावि क्वचिन् निष्क्रियत्वप्रतीतिः न स्यादिति वाच्यं। तत्र सामीप्याख्यदोषाद् भ्रमो भवति इति स्वीक्रियते। किञ्च भाष्ये यथा देवदस्य गतिपूर्विकां देशान्तरप्राप्तिमवलोक्य आदित्येऽपि गतिस्मरणम् इत्युक्तत्वात् चलनात्मककर्मणः प्रत्यक्षत्वमेव युक्तमिति स्पष्टं भाति। यज्ञेन यज्ञमयजन्त देवास्तानधर्माणि प्रथमान्यासन् इति श्रुतौ तानि धर्माणि यागादीनां धर्मत्वश्रवणात् यागस्य च ययति चोदनात् द्रव्यदेवताक्रियं समुदाये कृतार्थत्वात् तदुक्ते श्रवणाज्जुहोतेरासेचनादिकः स्यात् इति सूत्राभ्यां देवतोद्देशेन स्वद्रव्यपरित्यागो यागः स एव प्रक्षेपादिको होमः स्वीयस्य परिकीयत्वापादनं दानम् इति यागादीनां क्रियारूपत्वस्य निर्णीतत्वात् धर्माधर्मयोः कर्मत्वमेव युक्तं। लोकेपि यागादिषु धर्मशब्दप्रयोगः हिंसासुरापानादो अधर्मशब्दप्रयोगः शिष्टे क्रियमाणः धर्माधर्मयोः कर्मत्वं व्यवस्थापयते। उक्तञ्च अन्यस्याध्यमदृष्ट्वैव यागादीन् अनुतिष्ठतां धार्मिकत्वसमाख्यानं तद्योगादिति गम्यते। श्रेयस्करोऽपि याग एव न तु अपूर्वपदार्थः। श्रुत्यैव यागस्यैव श्रेयस्साधनतायाः अभिहितत्वात्। तथा हि ज्योतिष्टोमेन स्वर्गकामोयत इति श्रूयते। तत्र लिङ्लोटतव्यप्रत्ययुक्तेषु वाक्येषु द्वे भावने प्रतीयेते, शाब्दभावना आर्धभावना चेति। तत्र अर्थभावना सर्वाख्यातेषु प्रतीयते। शाब्दभावना तु
लिङ्गादिघटितवाक्येष्वेव प्रतीयते। आख्यातपदेन क्रियापदम् उच्यते, तत्र यजेत इत्यस्य भावेदित्यर्थः। किं भावे इत्याकाङ्क्षायां स्वर्गं भावेदिति, केन भावे इत्याकाङ्क्षायां यागः करणत्वेन अन्वेति। सर्वत्र क्रियापदेषु पठेत् इत्युक्तौ पठनेन कुर्यात्, गच्छेत् इत्युक्तौ गमनेन भावेत् इति विवरणस्य दर्शनात् अत्रापि यजेत इत्यत्र यागेन भावेत् इत्यर्थः स्वीक्रियते। कथं भावेत् इत्याकाङ्क्षायां प्रयाजादिभिः अङ्गानि सम्पाद्य भावेत् इति। पुनश्च यागस्य क्षणिकत्वात् कथं यागेन कालान्तरभाविनः स्वर्गस्य सम्पादनम् इति प्रश्ने श्रुतार्थः पत्या अपूर्वं कृत्वा इति शब्दः कल्प्यते। तथा च ज्योतिष्ठोमेन यागेन अपूर्वं कृत्वा स्वर्गं भावेत् इत्यर्थः सम्पद्यते। अतः यागेव धर्मः स्वर्गसाधनत्वात् श्रेयस्करः, अपूर्वस्य च यागेन स्वर्गे सम्पादनीये द्वारत्वमेवेति नापूर्वं धर्मपदवाच्यम्। उक्तञ्च श्रेयस्साधनता येषां नित्यं वेदात् प्रतीयते। यागक्रियायाः प्रत्यक्षत्वेपि तस्याः श्रेयस्साधनताकत्वं विध्येकगम्यमिति धर्मे चोदनायाः एव प्रामाण्यं धर्मलक्षणसूत्रोक्तं संगच्छते। उक्तञ्च श्रेयस्साधनता येषां नित्यं वेदात् प्रतीयते ताद्रूप्येण तो धर्मत्वं तस्मान्नेन्द्रियगोचरः। तदेवं कर्मणः प्रत्यक्षत्वं धर्माधर्मयोरपि कर्मत्वमिति भाट्टमतेन मानमीयोजकन्तेषा निरूपितम्। एवम् अत्र सामान्यपदार्थस्य कर्मपदार्थस्य विवेचनं कृतं। सामान्यपदार्थस्य अस्तित्वं सर्वैः न स्वीक्रियते, अतः सामान्यपदार्थस्य अस्तित्वं स्वीकार्यमेव इति बौद्धमतानां निराकरणपूर्वकं प्रतिपादितं। बौद्धाः सामान्यपदार्थं न स्वीकुर्वन्ति। तेषाम् आशयः गौः गौः इति प्रतीतिः अगोनिवृत्तिं बोधयति, अर्थात् गवेतरव्यावृत्तिं बोधयति। अतः गोशब्दः गोत्वजातिं न बोधयति, किन्तु गवेतरव्यावृत्तिमेव बोधयति। अतः गवेतरव्यावृत्तिरेव गोशब्दस्य अर्थः इत्यङ्गीक्रियते। अस्य निराकरणम् अत्र प्रतिपादितं, यतः लोके प्रत्ययद्वयं स्पष्टं सर्वैः अनुभूयते। घटो अस्ति इति अस्तित्वविषयकम् एकं प्रत्ययं, घटो नास्ति इति नास्तित्वविषयकम् एकं प्रत्ययम् इति प्रत्ययद्वयं सर्वे स्वीकुर्वन्ति। तर्हि अस्तित्वविषयस्यापि अपोहविषयकत्वकल्पने प्रमाणाभावात् गोरस्ति इति अस्तित्वविषयकप्रत्ययस्य सामान्यवाचकत्वं स्वीक्रियते। अतः मीमांसादर्शने आकृतिस्तु क्रियार्थत्वात् इत्यत्र आकृतिरेव शब्दार्थः इति प्रतिपादितः। अत्र एवं आकृतिप्रतिपादनं कृत्वा अपोहवादस्य निराकरणं कृत्वा प्राभाकरमतेन सह भाट्टमतस्य आकृतिस्वीकारस्य तुलनापि कृता। ग्रन्थकारैः प्राभाकरमतस्य निराकरणमपि कृतमस्ति। प्राभाकराः जातिं स्वीकुर्वन्ति, परन्तु सत्त्वजातिं न स्वीकुर्वन्ति, शब्दत्वजातिमपि न स्वीकुर्वन्ति, ब्राह्मणत्वादिजातिमपि न स्वीकुर्वन्ति। तस्य खण्डनं क्रियते घटस्थन् पटस्थन् इत्यादि प्रतीत्या सत्त्वजातिः सिद्ध्यत्येव। पूर्वाकारापरामर्शो नास्ति इति प्राभाकराणाम् आशयः। तत्र पूर्वाकारपरामर्शः अत्रापि अस्त्येव। घटस्थन् पटस्थन् गुणः सन् इत्यादौ पूर्वाकारपरामर्शः सामान्यरूपेण अस्ति, अतः सत्त्वन्नामजातिरपि स्वीकर्तव्यम् इति अत्र खण्डनं कृतमस्ति। एवम् अश्रुतशब्देपि अयं शब्दः इति ज्ञायते, अतः शब्दत्वजातिरपि स्वीकार्य। अतः प्राभाकरमतस्य खण्डनं कृत्वा आकृतिः जातिरेव, तस्य स्वीकारः अत्यन्तम् अपेक्षितः इति प्रतिपादितं। तदनन्तरं कर्मविषये विवेचनं कृतं, यतः चोदनालक्षणो अर्थो धर्मः इत्यत्र धर्मस्य कर्मरूपत्वं स्पष्टमुक्तमस्ति, अतः कर्मपदार्थः विवेचितः।
कर्मणां प्रत्यक्षत्वमपि अत्र प्रतिपाद्यते। यागादीनामेव धर्मत्वं कर्मरूपत्वमेव धर्मस्य इत्यपि प्रतिपाद्यते। अनेन अपूर्वमेव धर्मः इति ये वदन्ति नैयायिकाः प्राभाकराश्च तेषां मतं निराकृतं भवति। यतः यज्ञेन यज्ञमयन्त देवास्तानि धर्माणि प्रथमान्यासन् इत्यत्र यागादीनामेव धर्मत्वं श्रुतं। यागादयश्च क्रियाविशेषाः देवतोद्देशेन द्रव्यत्यागो यागः, त्यक्तस्य द्रव्यस्य अग्नौ प्रक्षेपः होमः इति सूत्रकारेणेव उच्यते। अतः क्रियारूपत्वात् धर्मस्य क्रियारूपत्वमेव अपूर्वस्य द्वारत्वमेव इत्यपि आचार्यैः प्रतिपादितम्। एवञ्च मानवीयोदयग्रन्थदिशा कर्मपदार्थः लक्षणनिरूपणपूर्वकं प्रतिपादितः, सामान्यपदार्थस्य अपि निरूपणं कृतं। सर्वेभ्यो धन्यवादः। नमो नमः।